सर्वेभ्यो नमः। भारतस्य संविधानम् उद्देशिका, वयं भारतस्य जनाः भारतं सम्पूर्ण प्रभुत्व सम्पन्नं समाजवादिनं सम्प्रदाय निरपेक्षं लोकतन्त्रात्मकं गणराज्यं विधातुं, तस्य समस्ता नागरिकांश्च सामाजिकं आर्थिकं राजनीतिकं च न्यायं विचारस्य अभिव्यक्तेः आस्थाया धर्मस्य उपासनायाश्च स्वतन्त्रतां प्रतिष्ठाया अवसरस्य च समतां प्रापयितुं तेषु सर्वेषु च व्यक्तिगौरवस्य राष्ट्रस्य एकताया अखण्डतायाश्च सुनिश्चायिकां बन्धुतां वर्धयितुं दृढ संकल्पा अस्यां अस्मदीयायां संविधान सभायां अद्य ख्रीष्टीय न चत्वारिंशत् अधिकं नवदशशतं तमे वर्षे नवम्बर मासस्य षड्विंशतिः तमे दिनाङ्के षट् अधिकं द्विसहस्रतमे विक्रम संवत्सरे मार्च शीर्षे शुक्ल कक्षे सप्तम्यां तिथौ एतेनविधं संविधानम् अङ्गीकृतम् अधिनिमितम् आत्मार्पितं च कुर्महे। धन्यवादः।